श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमुपजीवते अधिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाग्नेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरोऽध्यात्मं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ठ्याविधस्थ्यान्तेनाभ्यामुपरि तिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थूलं भत्याकोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महारग्निर्विश्वार्चिर्विश्वतो मुखः सोऽघ्रभुग्विभजन् तिष्ठन्नाहारमुजरः कविः तिर्यघोर्दमदश्यायीरश्मयस्तस्य सन्तता सन्थापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थः विद्युल्लेखे भवाश्वरः नेवारशूकवत्तन्वे पीताभास्वत्यणूपमा तस्य शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र श्रोक्षरः परमश्वराढ हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्य शानः यदन्नेनास्य महिमा अथोऽध्यायागश्च पूरुषः आदोऽस्य विश्वभूतानि प्रपादस्यामृतं दिवे प्रपादूर्तोदयेत् पुरुषः आदोऽस्येहात् भवात् पुनः तथो विश्वं गच्छामद शासनानशनेऽभि तस्मात् विराडजायत विराजो अधिपुरुषः सजाधो अत्यरिश्चथ पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदः वसन्तो अस्यासीदाज्यम् ग्रीष्मैत्मः शरद्भविः सप्तास्यासन् परितयः त्रिसब्धः समितकृताः देवायत्यघ्यन्तन्वानाः अभद्नन् पुरुषं पशुं तं यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्या ऋषयश्च तस्मादज्ञात् सर्वोदः अमृतं प्रसुत
दधाध्यम् अशोकस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादज्ञात् सर्वोदः वृचः सामानि सग्धिरे छन्दागुंसग्धुरे तस्माद् यदुस्तस्मानजायत तस्मादस्माजायन्त एकेशोभयादतः गावो हजग्धुरे तस्माज्जाता अजावयः यत्पुरुषं व्यततुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्छयते ब्राह्मणोऽस्य मुखमासेत् बाहुराजन्यश्चितः ऊरूतस्य त्वैश्च अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षम् शीष्णोद्यौ समवर्तत अभ्यां भूमिर्दिशस्तोत्राः तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदने यदास्ते दाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशस्ततस्रजः त्वमेवं विद्वान्नमृतैः भवति अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूत पृथिवेरसाच्च विश्वकर्मणः समवर्तसादि तस्य त्वष्टाभितु तद्रूपमेदि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृतैः भवति अन्यः पन्था विद्यते हनाय प्रजापतिश्शर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिम् नरेर्चेनां पदमिच्छन्ति भेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋषं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवीर्स्वस्तिरस्तृणः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजम् तन्नोऽस्तु धिपते चतुष्पते ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् सुख करता दुख हरता जय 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 गणराया सुख करता दुख हरता जय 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 गणराया सुख करता दुख हरता जय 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 गणराया गणपति देवा मंगल देवा जय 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 गणराया गणपति देवा मंगल देवा जय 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 गणराया प्रथम प्रार्थना श्री गणराया प्रथम
जय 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 गणराया
मुरारे मुरहर पाणी वर शंकर मुरारे शांति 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 समस्त लोका समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।